नमस्ते, कथमस्ति भवती? अहं कुशलिनी सुजाता। कथं भवन्तः सर्वे? उत्तमम्। ईश्वर अनुग्रहेण मम स्वास्थ्यं सम्यक् अस्ति। किं वयं माल् गच्छावः? किमर्थम्? अहम् अध्ययनार्थं संस्कृतपुस्तकम् इच्छामि। किं त्वं वया माल् गच्छावसि? आम्, त्वं कानि पुस्तकानि इच्छासि? अहं संस्कृतव्याकरणं च कथासाहित्यम् इच्छामि। पश्य, 5 निमिषे दूरे एकः मालः अस्ति। पादचारेण ग्रहीतुं शक्यते। गच्छावः? अस्तु, गच्छावः। पश्य, मध्याह्ने 12 जातः। इदानीं भोजनस्य समयः अस्ति। खादितुम् इच्छासि वा? उत्तमं सुजाता भगिनी, मम अतीव क्षुधार्तः। किं खादितुम् इच्छासि? मम समोसा च आम्रसः इच्छामि। त्वं किं खादितुम् इच्छासि वा? अहम् इड्ली खादितुम् इच्छामि। सर्वपदार्थाः उत्तमः अस्ति। एषः कालयः विलम्बितमस्ति। पश्य, अपराह्ने 1 जातः। बालकाः विद्यालयात् गृहम् आगच्छन्ति। अतः गृहं गच्छावः। उत्तमं सुजाता भगिनी, पुनर्मिलामः। पुनर्मिलामः। नमस्ते।